क्षयाय जन्मथ आपो जन यथा तनः। ପୁଣ୍ୟାହବାଚନ କରିବାକୁ ଦିଅନ୍ତୁ। ହାତରେ ମୁଠେଇକି ଧରନ୍ତୁ, ଆପଣ ହାତ ଲଗାନ୍ତୁ। ପୁଣ୍ୟାହಂ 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 एवमस्तु विज्ञापयोच्यता। गोब्राह्मणेभ्यः शुभं भवतु, राज्ञः प्रजानं शान्तिर्भवतु। नागस्य गोत्रोत्पन्नः श्रीमान् पूर्णचन्द्रदासतस्य धर्मपत्नी जानी दास्याः उभयो दम्पत्यो करिष्यमाणमनमिष्टफलप्राप्तिपूर्वकम् चञ्चैपरा जनपदस्थ सर्वेषां भक्तवृन्दानां ब्राह्मण क्षत्रिय वैश्य शूद्र चतुर्णां जातीनां द्विपद चतुष्पद समस्त प्राणिनां आयु आरोग्य कामनार्थे श्री भगवती परमम्बा चाणीश्वरी देव्याः चरणारविन्द आशीर्वाद कृपा भिक्षा पूर्वकं जीर्णोद्धार पूर्व रात्रौ अंकुरोद्गम समये पूजन कर्मारंभ क्रियते। तदित्यादि ताराबार ग्रहयोग नक्षत्राणां अमृत योगस्तु सर्वेण भद्राः सम्यक् रूपेण एकादशस्था फलदा भवन्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु। ହାତରେ କୁଶ ଟିକେ ଧରନ୍ତୁ, ବେଶୀ ଆଙ୍ଗୁଠି ଲଗେଇବେ ନାହିଁ। शान्तिके भूरसि चैव पौष्टिके गरुडस्य तन्धनमसि अन्यकर्मणेषु चाप्यवलोकनम्। ॐ वरुणस्य बन्धनमसि, वरुणस्य स्कम्भजलजनिस्थः, वरुणस्यारुतस्य वन्यसे, वरुणस्यारुता सपदि मासेनः। नमः पन्नाजदपन्नसदाजदनमोद्गुणमानाय च विघ्नवेदनमाक्षिदवेदकक्षिदवेदनमा यस्मद्भ्यो नमो महाकरिकेभ्यो देवानग्नोदयभ्यो नमो विचन्यत्यभ्यो नमो विचन्यत्यभ्यो नमः आगतेभ्यः। जाफल निर्जाफला अपुष्पाजा पुष्पणे बृहस्पते प्रसतस्तावनं जत्तर्गोहसः। ॐ श्रीन्द्रदिव प्रार्थनेषु घनासु वातप्रव्यः पतजन्तियौहः ऋतस्य धारा अरुषो नवादिकष्टाभिन्नं मोहे विपिन्नमानः। ॐ काण्डात्कण्डप्रोहन्ति पुर्गवसस्परे एवाह द्रव्ये सहस्रेण शतेन च बदरी सर्वशत्रुचयङ्करी बदरी वर्धते नित्यम् आयु प्रज्ञा दशो वनौ। अलङ्करणमसि अलङ्करणमे भुजासः। घटस्थानस्मिन् स्थिरो भवः। ॐ नमस्कार कलशस्य रुद्रकण्ठविष्णु भगवतिना अधस्तैव स्थितो ब्रह्मा मध्यमात्रो गणासुतः कुकोदसागरा सप्त सप्तमी पाकवसुन्धा उदये सर्वतीर्थानि चिन्तयन्त्वा प्रपूजये घटस्थां श्रीं स्थिरो भवः। ॐ गणानां त्वां गणपतिं हवामहे गङ्गजन्नामपमस्रवस्तमः ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आशृण्वन्नोऽभिषेकसादनं गणपतये नमः। गणपतिमावाहयामि अत्रागच्छय्यागच्छय्य विष्टाम् अत्राधिष्ठानं गुरोवत्पुजां गृहाणं परमेश्वरः। आवाहनं संस्थापनं सनिध्यानं समिदोहनं सकलीकरणम् उदयाय नमः स्वाहा। शिवाय भूषणकवचाय नेत्रप्रदाय भूषणहस्त्राधिपत अवरुन्धनं देवमुद्रां महापत्रा परमीकरणाय। ॐ तत्ताय निर्ब्रह्मणापं नमामः सदा शास्ते नमामहद्भिः अहीर्मानाभराय नमः। वरुणमावाहयामि वरुणस्त्वा गच्छ। शरणमहं प्रपद्ये सुनरसिदासे नमः ग्राममेव पायै नमः। एतद्यो देवताभ्यः इहागच्छता एतद्यो देवताभ्यो हृदिगन्धो नमः।